इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। भारतीय रिजर्व बैंक इत्यस्य मौद्रिक नीतेः समीक्षोपवेशने रेपो दर इत्यस्मिन् परिवर्तनं विनैव 6.5% प्रतिदानाङ्कः पूर्ववदेव स्थापितोऽस्ति। केन्द्रेण जलाप्लावनेन ग्रसिताय सिक्किम राज्याय आपत्सहयोगरूपेण 45 कोटिरूप्यकाणां सहयोगः स्वीकृतः। राशिरियम् अस्मै सत्राय राज्य आपदुद्धार सहयोग कोषात् केन्द्रीय पक्षतः भागराशिः अस्ति। केन्द्रीय वाणिज्योद्योग मन्त्रिणा पीयूष गोयलेन उक्तं यत् भारत संयुक्त अरब अमीरातयोर्मध्ये मैत्रीभावेन सहयोगेन च कार्याचरणस्य अवसराः उपलभ्यन्ते। अपि च चीनदेशस्य हांगचो नगरे समायोज्यमानायाम् एशियाई क्रीडायां भारतेन आहत्य ऐतिहासिकरूपेण 93 पदकानि सञ्चितानि। 100 पदकानां लक्ष्यं प्रति च द्रुतगत्या भारतं वरिवर्धते। अथ वार्ताः विस्तरेण। भारतीय रिजर्व बैंक इत्यस्य मौद्रिक नीतेः समीक्षोपवेशने रेपो दर इत्यस्मिन् परिवर्तनं विनैव 6.5% गणनाङ्कः पूर्ववदेव स्थापितोऽस्ति। उपवेशनमिदं RBI इत्यस्य मौद्रिक नीतिसमित्याः द्विमासिकोपवेशनम् आसीत्, यस्मिन् प्रतिदानप्रतिशतस्य निर्णयो नीतः। मुम्बई समित्याः उपवेशनानन्तरं RBI प्रमुखेण शक्तिकान्तदासेन प्रोक्तं यत् ऋणप्रतिदानम् अपरिवर्तितमेव स्थास्यतीति। RBI पक्षतः प्रसारित वक्तव्यानुसारं व्यापकरूपेण आर्थिक वित्तीयानां च घटनाक्रमाणां विस्तृतानुशीलनानन्तरं समित्या सातत्येन चतुर्थे द्विमासिकोपवेशनेपि प्रतिदानराशेः प्रतिशतं यथावदेव स्थापितमस्ति। केन्द्रप्रशासनेन जलाप्लावनेन ग्रसिताय सिक्किम राज्याय आपत्सहयोगरूपेण 45 कोटिरूप्यकाणां सहयोगः कृतः। राशिरियम् अस्मै सत्राय राज्य आपदुद्धार सहयोग कोषात् केन्द्रीय पक्षतः भागराशिः अस्ति। केन्द्रीय गृहमन्त्रालयेन हानेः आकलनाय एकम् अन्तःमन्त्रालयीय केन्द्रीय दलं घटितमस्ति। गृहमन्त्रालयेन ज्ञापितं यत् दलमिदं शीघ्रमेव सिक्किम राज्यस्य जलाप्लावितक्षेत्राणां यात्रां विधास्यति। अस्याकलनाधारणेन राज्याय अतिरिक्त केन्द्रीय सहायतापि स्वीकरिष्यते। विनाशकारिणा आकस्मिक जलप्रलयेन 29 जनाः मृताः। राज्य आपदुद्धार प्रबन्धन विभागेनोक्तं यत् सैनिकान् सम्मेल्य आहत्य 3,100 जनाः लुप्ताः सन्तीति। केन्द्रीय वाणिज्योद्योग मन्त्रिणा पीयूष गोयलेन उक्तं यत् भारत संयुक्त अरब अमीरातयोः मध्ये मैत्रीभावेन सहयोगेन च कार्याचरणस्य अवसराः उपलभ्यन्ते। अद्य आबुधाबी चैम्बर इत्यनेन आयोजिते भारत संयुक्त अरब अमीरातयोः शीर्ष उद्यमीनाम् उपवेशनं सम्बोधयता मन्त्रिणा उक्तं यत् सहयोगात्मकोऽयं सम्बन्धः भारत संयुक्त अरब अमीरातयोः मध्ये खाद्यसुरक्षा, शिक्षा, ऊर्जा सुरक्षा, जलवायु परिवर्तनस्य समस्या समाधानाय अंतरिक्ष प्रौद्योगिक्याः महत्वपूर्ण क्षेत्राधारितं वर्तते। अद्य तेनोक्तं यत् स्टार्टअप 20, B20, UAE इंडिया बिजनेस काउंसिल, भारत बाजार इत्येतादृशाः उपक्रमाः उभयोः देशयोः मध्ये महत्वपूर्णां भूमिकां निभालयिष्यन्ति। तेनोक्तं यत् अनेक पारस्परिक सम्बन्धेन उभयोः देशयोः मध्ये व्यापक आर्थिक सहयोगितायै एकः दृढाधारः निर्मीयते। केन्द्रीय मन्त्रिणा उक्तं यत् 40 कोट्यधिक एकाब्जं यावत् आकांक्षी नागरिकैः साकं भारतम् एकेन बृहत्तम आपणरूपेण संयुक्त अरब अमीरात देशाय व्यापार क्षेत्रं प्रददाति। तेन उद्यमिनः अस्यावसरस्य लाभग्रहणाय प्रोत्साहिताः। श्री गोयलेन उक्तं यत् भारतेन विश्वस्य बृहत्तमा पंचमी अर्थव्यवस्थात्वेन प्रतिस्थापनयात्रायाम् उल्लेखनीयः आर्थिक विकासः कृतः इत्यपि उक्तम्। संस्कृतवार्तायाः संस्करणमिदं
इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। अद्य अस्ति विश्व मस्तिष्क पक्षाघात दिवसः। सेरेब्रल पॉल्सी इत्यमुं प्रति जागरूकताभिवर्धनाय दिवसोऽयं विश्वस्मिन् अक्टोबर मासस्य 6 दिनाङ्के परिपाल्यते। अस्य वर्षस्य केन्द्रीय भावः वर्तते टुगेदर स्ट्रॉन्गर इति, इत्युक्ते ऐक्यभावं सशक्तभाव्यमिति। दिवसोऽयं मस्तिष्कपक्षाघातेन पीडितजनैः सह अन्येषां जनानां सहयोगस्य पारस्परिकसमर्थनस्य च महत्त्वं दर्शयति। अनेन रोगेण पीडितः जनः प्रचलने आत्मनः सन्तुलनस्थापने च प्रायः असमर्थः भवति। खेलमन्त्रिणा अनुराग सिंह ठाकुरेण एशियाई क्रीडास्पर्धासु बाणसन्धाने कांस्यपदकप्राप्तौ महिलादलं वर्धापितम्। स्मरणीयमस्ति यत् अस्यां स्पर्धायां भारतपक्षतः अंकिता भगत, भजन कौर, सिमरनजीत कौर इत्येताः सरसन्धयित्र्यः युवत्यः प्रतिभागित्वम् अकुर्वन्। श्री ठाकुरेण एकस्मिन् सञ्चारतन्त्रे उक्तं यत् दशोत्तर-2000तमवर्षानन्तरम् अस्यां स्पर्धायां भारतस्य प्रथमा उपलब्धिः प्रशंसनीया अस्तीति। श्रीनगरे तमालपत्रस्य नियन्त्रण प्रयासाधारितम् एकदिवसीयस्य प्रसारमाध्यमानां कार्यशाला इत्यस्य उद्घाटनं विहितम्। कश्मीर उपत्यकायां राज्यपालस्य सलाहकारेण राजीव राय भटनागर इत्यनेन उद्घाटनमिदं ह्यः कृतम्। विषयेऽस्मिन् जागरूकताभिवर्धनाय अस्मिन् वार्तातन्त्रसम्बद्धानां जनानां च सहभागिताभिवर्धनाय कश्मीरस्य स्वास्थ्यसेवा निदेशालयेन कार्यशालेयं घटितास्ति। अवसरेऽस्मिन् भटनागरेण उक्तं यत् तमालपत्रस्य दुष्प्रभावैः परिरक्षणाय हितधारकैः सह समन्वयः महत्वपूर्णः अस्तीति। मुम्बईनगरे गोरेगांव इत्यत्र आजादोद्यानस्य समीपे एकस्मिन् सप्ततलात्मके भवने अद्य प्रातः अग्निकाण्डे 7 जनाः मृत्युमुपगताः, 40 जनाश्च व्रणिताः। 5 जनानां स्थितिः गम्भीरा अस्ति इत्युच्यते। 51 जनाः संरक्षिताः। भवनस्य अद्य आपणे सामग्रीषु वाहनेषु च अग्निदोषः अजायत। ईरानस्य मानवाधिकार कार्यकर्त्री नरगिस मोहम्मदी इत्यस्यै महिलानाम् उत्पीडनं विरुध्य संघर्षाय 23 वर्षस्यास्य नोबेल शान्ति पुरस्कारः प्रदत्तः। सा सम्प्रति कारागारे एव अस्ति। सा नोबेल पुरस्कारः प्राप्तकर्त्री 29तमा महिला अस्ति। सा ईरानस्य प्रमुखेषु मानवाधिकार कार्यकर्तृषु अन्यतमा अस्ति। सुश्री मोहम्मदी 13 वारं कारागृहं गता। 5 वारं तस्यां दोषाः सिद्धाः। आहत्य 31 वर्षाणि यावत् कारागृहगमनेन सह विभिन्नैः दण्डैः सा दण्डिता। नॉर्वे देशीयेन नोबेल समित्या ईराने महिलोत्पीडनं विरुध्य संघर्षाय सर्वेषां कृते मानवाधिकाराय च नरगिस मोहम्मदी इत्यस्यै पुरस्कारप्रदानस्य निर्णयो नीतः। अन्ते क्रीडावार्तायां चीनदेशस्य हाङ्गझौ नगरे समायोज्यमानायाम् एशियाई क्रीडायां भारतेन आहत्य ऐतिहासिकरूपेण 93 पदकानि सञ्चितानि। येषु 21 स्वर्णपदकानि, 33 रजतपदकानि, 49 कांस्यपदकानि च सन्ति। सम्प्रति पदकगणनायां भारतं 4थे स्थाने अस्ति। भारतं स्वस्य 100 पदकानां लक्ष्यं प्रति द्रुतगत्या वरिवर्धते। अद्य शरसन्धानक्रीडायां भारतीय रिकर्व इति वर्गीय महिलादलेन पराजयानन्तरं कांस्यपदकं प्राप्तं, यत्र पुरुषदलेन दक्षिणकोरियां विरुध्य अन्तिमपक्षे रजतपदकं प्राप्तं। भारतस्य महिलादलं थाईलैंड देशं विरुध्य पराजयानन्तरं सेपकत्ताक्रो इति क्रीडायाम् उपान्तिमचक्रे कांस्यपदकं प्राप्तवत्। सोनमः महिलानां मुक्तशैल्यात्मकायां 62 किलोग्राम भारात्मक मल्लयुद्धक्रीडायां चीनदेशस्य लांगजियांग विरुध्य 7-5 इति अंकान्तरालेण कांस्यपदकं प्राप्तवती। किरण बिश्नोई महिला मुक्तशैल्याः 76 किलोग्राम वर्गीये मंगोलिया देशस्य अरिउन्जर्गल गणवातं विरुध्य 6-3 इति अंकेन कांस्यपदकं प्राप्तवती।